तो मित्रों આપણે આવી ગયા છે ગોદલસના મંદિરે। આપણા અહીંયા ઝવેરાનું મુહૂર્ત કરવાનું છે અને ઈતોને મોળા મોળા આવશે। ઝવેરા તૈયાર કરી નાખ્યા છે બસ આગળ બોલો ગુરુ ગોદરનાથ બોલો આશાપુરા स्वस्ति नक्षारक्षो हरिष्टनेमि स्वस्ति नो बृहस्पति ददातु। गजानन गणपति महाराज की भद्रं कर्णे शृणुयाम देवा भद्रं पश्येमा सति तद्वाह स्थिरे रंगे दुष्टवाधितनो याश्रे स्वयं सुखिनां भवने सुलक्ष्मी पापात्मनां कृतिनां हृदयेषु बुद्धि श्रद्धा सदां कुलजनां भववत्सलज्जा त्वं दास्तदास्त परिपालय देवी विश्वं बोलो आशापुरा जय गुरु गदरनाथ गुरु महाराज की जय। भवन्तु नारद्यां श्रीगणायचा नीचतबोधना भवन्तु यजमानस्य आशीर्वाद परायणं गंगा सिंधु सरस्वती च यमुना गोदावरी नर्मदा कावेरी सरयू महेन्द्रतनया यश्रे स्वयं सुखिनां भवने सुलक्ष्मी पापात्मनां कृतिनां हृदयेषु बुद्धि श्रद्धा सदां कुलजनां भववत्सलज्जा त्वं दासदास परिपालय देवी विश्वं बोलो आशापुरा की जय। गुरु महाराज की जय। बोला जय बोलवानी आप झूठ से बोलवानी हां पट्टा पापा बोलवानो बंधु सस्ती बंधुना नारद्यानु श्रीगणाय चानी चाले गंगा सिंधु सरस्वती जयमुना गोदावरी नर्मदा कावेरी सरयू महेन्द्रतनया चर्मं वदि वेदिका क्षिप्रा वेदवती महासुर नदी ज्ञाता गया खंडकी पूर्णा पूर्ण जले समुद्र चैता स्नानं सदा मंगलम याश्रे स्वयं सुखिनां भवने सुलक्ष्मी पापात्मनां कृतिनां हृदयेषु बुद्धि श्रद्धा सदां कुलजनां भववत्सलज्जा त्वं तास्तदास्त परिपालय देवी विश्वं किं वर्णया तव रूपमचिन्तमेत किञ्चातिवेदुषरक्षरकारि भूरि गजानन गणपति महाराज की जय। गुरुदेवी आशापुरा की जय। स्वस्ति श्रिया विनाशाख्या धर्मकल्याण वृद्धिदा विनायकं प्रिया नित्यत्वान्त स्वस्ति भवन् पुनः नारद्यानुगणाय च नीचतबोधना भवन्तु यजमानस्य आशीर्वाद परायण मन्त्रणा सफला सन्तु सन्तु पूर्ण मनोरथा शत्रुनां बुद्धिना दस्तु मित्रनां प्रतियस्तव माताजीने प्रार्थना करवानी का લીલોતરી જેવી સવ એ સદા માં જગાપુરા ગમન લીલોતરી રે માની કૃપા રે ગુરુ મહારાજની કૃપા રે स्वस्तिरेन्द्रो व्रतजवाः स्वस्तिना पूर्धा विश्ववेदाः स्वस्ति नक्षारक्षो हरिष्टनेमि स्वस्ति नो बृहस्पति तदार्दो नमस्कारं नमस्काराय नेतपोतना भवन्तु यजमानस्य आशीर्वादपरायण भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येम सदितद्वाः स्थिरे रङ्गे दुस्तवाधिततनो छोटा कविता भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येम सदितद्वा स्थिरे रङ्गे दुस्तवा वितदनो दिहते वहिते वहितं यदायुः नमस्कारं समर्पयामि च नमस्करोमि। बोलो जुगणिया स्वस्ति श्रिया विनाशाख्या धर्मकल्याण वृद्धिदा विनायकं प्रिया नित्यत्वान्त स्वस्ति भवन्तु नः।
भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येम सति दद्वाः स्थिरे रङ्गे दुष्टुवा सिततनो दिहते वहिते वहितं यदायुः भवन्तु नः नारदारी ओं भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येम सति दद्वाः स्थिरे रङ्गे दुष्टुवा विगतनो दिहते वहिते वहितं यदायुः स्वस्ति न इन्द्रो वृधजवाः स्वस्ति न पूर्वा विश्ववेदाः स्वस्ति नक्षारक्षो अरिष्टनेमि स्वस्ति नो बृहस्पति ददातुः। जय गुरु महाराज गुरु बद्रनाथ गुरु महाराज की जय। याश्रे स्वयं सुखिदिना भवते सुलक्ष्मी पापात्मनां सुखिदिना हृदेषु बुद्धि श्रद्धा सदां तुलजनां याश्रे स्वयं सुखिदिना भवने सुलक्ष्मी पापात्मनां सुखिदिना हृदेषु बुद्धि श्रद्धा सदां तुलजनां भववश्यता सदा परिपालय देवी विश्वं नमस्कारं नमस्करोमि। बोलो कुलदेवी आशापुरा की जय। देवा भद्रं पश्येम सति दद्वाः स्थिरे रङ्गे दुष्टुवा सिततनो दिहते वहिते वहितं यदायुः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येम सति दद्वाः स्थिरे रङ्गे दुष्टुवा सिततनो दिहते वहिते वहितं यदायुः। गुरु बद्रनाथ गुरु महाराज की जय। दिहते वहिते वहितं यदायुः पोचक छोटा पविता याश्रे स्वयं सुखिदिनां भवनेषु लक्ष्मी पापात्मनां कृतिदिनां हृदेषु बुद्धि श्रद्धा सदां कुलजनां भववत्सलज्जा भवन्ता सदा परिपालय देवी विश्व। बोलो कुलदेवी आशापुरा की जय। भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येम सति दद्वाः स्थिरे रङ्गे दुष्टुवा सिततनो दिहते वहिते वहितं यदायुः। स्वस्ति श्रिया विनाशाख्या धर्मकल्याणवृत्तिदा विनायकं प्रिया नित्यध्वान्त्य स्वस्ति भवन्तु नः। याश्रे स्वयं सुखिदिनां भवनेषु लक्ष्मी पापात्मनां कृतिदिनां हृदेषु बुद्धि श्रद्धा सदां कुलजनां भववत्सलज्जा गंगा सिंधु सरस्वती च यमुना गोदावरी नर्मदा कावेरी सरयू मणिगंगा चर्मवती वेदिका त्रिपुरा वेदवती महासुर नदी ज्ञाता गया। भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येम सति दद्वाः स्थिरे रङ्गे दुष्टुवा सिततनो दिहते वहिते वहितं यदायुः। जय जय। વિધિ કરીને આવે પ્રવાસીઓને પૈસા આપી રહ્યા છે। પૂજા થઈ રહી છે બધી। गंधाक्ष पुष्पाणि समर्पय बेटा करो ना
गुरु ब्रह्मा गुरु विष्णु गुरु देवो महेश्वर गुरु साक्षात् परब्रह्म तस्मै श्री गुरुवे नमो नमः सद्गुरुदेवताभ्यो नमो नमः मालाकमण्डल शेखर जय बोलो गुरु वेदिका क्षिप्रा वेदवती महास्वर नदी जाता गया गंदगी पूर्णा पूर्ण जले समुद्र स्नानं तथा मंगलम धरणी મિત્રો હમણાંનું વૃક્ષ વાવવાનું છે. ગુરુ મહારાજનું પ્રિય વૃક્ષ છે. मालाकमंडल शेखर नीचला माडमरोति जलचलाकरमा विराजे कुंचादि अस्त्र कमले शुभ संगत करैवा नमो विधि हरि स्वरूप दत्त अवधूत चिंतन श्री गुरुदेव दत्त बोलो गुरु गोदरनाथ महाराज की जय मात की जय आशापुरा मात की जय जय गुरु महाराज बोलो गुरु महाराज की जय ઉમરો ઓલું કહે છે ગુરુ મહારાજનું પ્રિય ઝાડ હતું. તો મિત્રો જવારા કુવાસીને આપી દીધા છે અને વનકુંડમાં હવે જવારાનું મુહૂર્ત કરવાનું છે. મિત્રો અહીંથી ભરીને હવન કુંડના આજુબાજુ જવારા વાપવાના છે. મિત્રો અહીંયાથી લઈને ત્યાં હવન વાપવાના છે. પછી અહીંથી ત્યાં હવનકુંડમાં જવારાનું મુહૂર્ત કરી દીધું છે. અહીંયા આપણે હવનકુંડ બનાવી છે. તો મિત્રો હવે મળી ગયું. આમ તો બ્લોગ છે. જય ગુરુ.